लीलावती अग्निकार्यं, वागीश्वरी वागीश्वरावाहनम्, ॐ ऐं कवचाय नमः, ॐ हां वागीश्वरी वागीश्वरासनाय नमः। इन्दुनिभपञ्चमुखहस्तदशयुक्तं शूलमृगटङ्कमसि वज्रमभयं स्यात् पाशवरदाङ्कुशमणिज्वलनवामे श्वेतकमलासन सदाशिवस्वरूपम्। ॐ हां वागीश्वरी वागीश्वरमूर्तये नमः। ॐ हः अस्त्राय नमः। ॐ हां हौं शिवाय नमः। ॐ हः अस्त्राय हूं फट्। ॐ हः अस्त्राय हूं फट्। ॐ हः अस्त्राय हूं फट्। ॐ हां हं हां वह्निमूर्तये नमः। ॐ हां हं हां वह्निमूर्तये नमः। ॐ हां हं हां वह्निचेतनाय नमः। ॐ हों ईशानमूर्धाय नमः। ॐ ह्रीं तत्पुरुषवक्त्राय नमः। ॐ हुं अघोरहृदयाय नमः। ॐ ह्रीं वामदेवगुह्याय नमः। ॐ हं सद्योजातमूर्तये नमः। ॐ हां शिवाग्निस्त्वं हुतासन। ॐ हां ब्रह्मणे नमः। ॐ हां विष्णवे नमः। ॐ हां रुद्राय नमः। ॐ हां अनन्ताय नमः। ॐ हां हृदयाय स्वाहा। ॐ ह्रीं शिरसे स्वाहा। ॐ हूं शिखायै स्वाहा। ॐ हैं कवचाय स्वाहा। ॐ हौं नेत्रेभ्यो स्वाहा। ॐ हः अस्त्राय स्वाहा।